क्षीणोक्तिस्मामधिगम्य महेश्वरात् कृतं व्याकरणं प्रोक्तं तस्मै पाणिनिना नमः। भाष्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। मम ध्वनिः श्रूयते वा? आम् आचार्य। श्रूयते महोदय। हरि ओम्। आं श्रूयते। वर्गस्य आरम्भं कुर्मः। अद्य इदानीं वयं गतदिवसे इदानीं म्यूट् कुर्वन्तु भवन्तः। गतदिवसे वयं इत्यर्थानां प्रीयमाणः इति सूत्रपर्यन्तं वयं पठितवन्तः। ततः वयम् इदानीम् अग्रे गच्छामः। कृपया म्यूट् कुर्वन्तु भवन्तः। बहु ध्वनिः आयाति। अग्रे अग्रिमं सूत्रमस्ति एतस्मिन् प्रकरणे। स्क्रीन् शेर् करिष्यामि। श्लाघह्नुङ्स्थाशपां ञिप्स्यमानः इति अग्रिमं सूत्रमस्ति। श्लाघह्नुङ्स्थाशपां ञिप्स्यमानः इति अग्रिमं सूत्रम्। तत्र एवमस्ति, श्लाघश्च ह्नुञ्च स्थाश्च शप्च तेषाम् इतरेतरयोगद्वन्द्वः श्लाघह्नुङ्स्थाशपाः तेषां श्लाघह्नुङ्स्थाशपाम् इति तत्र तस्य विग्रहवाक्यम्। मम मम बहु अत्यन्तं विनयपूर्वकं निवेदनमस्ति, कृपया भवन्तः म्यूट् कृत्वा उपविशन्तु। यदा एतद् उद्घाट्य स्थापयित्वा पुनः अन्यकार्याणि करोति चेत् मम बहु कष्टं भवति। कृपया म्यूट् कुर्वन्तु। सिम्रन् भवती अस्ति चेत् कृपया एतत् पश्यतु। आमाम्। श्लाघह्नुङ्स्थाशपां ञीप्स्यमानः इति अस्ति। तत्र एवमस्ति, तत्र केचन शब्दाः सन्ति। श्लाघः, श्लाघश्च, ह्नुञ्च, स्थाश्च, शप च तेषाम् इतरेतरयोगद्वन्द्वः श्लाघह्नुङ्स्थाशपाः तेषाम् इति श्लाघह्नुङ्स्थाशपाम् इति तत्र एतस्य विग्रहवाक्यम्। ञीप्स्यमानः इति अपि अस्ति। ञीप्स्यमानः इति प्रथमान्तः तत्र यः यं ज्ञापयितुमिच्छति सः ञीप्स्यमानः इति तस्य आशयः। ञीप्स्यमानः इत्युक्ते यं ज्ञापयितुमिच्छति इत्यर्थे तत्र अस्ति। भवन्तः बालमनोरमां द्रष्टुं शक्नुवन्ति। अत्र एते धातवः, एतेषां धातूनां प्रयोगः। के धातवः? श्लाघ कथने इति एकः धातु, ह्नुङ् अपनयने इति एकः धातुः, ष्ठागतिनिवृत्तौ शप उपालम्भे इति येषां द्वन्द्वः श्लाघह्नुङ्स्थाशपाम् इति अस्ति। तत्र शपाम् इत्यनन्तरं प्रयोगे इत्यध्याहार्यम् इत्युक्ते श्लाघह्नुङ् स्था शपां प्रयोगे इति अर्थः स्वीकरणीयः इति आचार्यस्य मतम्।
श्लाघ क्नुक्स्थाशपां प्रयोगे नीप्स्यमानः नीप्स्यमानः इति ज्ञापनवाचिनः ज्ञपे ज्ञपेः सन्नन्तात् कर्मणि शानच् प्रत्ययः इति नीप्स्यमानः इति तत्र श्लाघादीनां स्तुत्यादिना बोधनम् अर्थः इति श्लाघक्नुक्स्थाशपां तत्र प्रयोगः इत्युक्ते श्लाघादीनां स्तुत्यादीनां बोधनम् अर्थः। नीप्स्यमानः इत्यस्य विवरणं पश्यतु। नीप्स्यमानः इति लिङ्गात् ज्ञापनवाचिनः तत्र ज्ञप इति अस्ति। ज्ञपयः ज्ञप ततः सन्नन्तः तस्मात् कर्मणि शानच् प्रत्ययः भवति नीप्स्यमानः इति। अर्थात् यं ज्ञापयितुम् इच्छति, यं ज्ञापयितुम् इच्छति अथवा बोधयितुम् इच्छति, ज्ञापयितुम् इच्छति। कारणं तत्र एतत् सर्वं बोधनविषयः, ज्ञापनविषयः, कथनं यं कमपि उद्दिश्य कथयति खलु। ननु अपनयनं यदा किञ्चित् गोपयति इति तादृश अर्थः भवति। तर्हि कमपि उद्दिश्य एव भवति, तत्रापि नीप्स्यमानः कोऽपि भवति। अनन्तरं गतिनिवृत्तौ इति तर्हि कस्यापि कृते वयं तिष्ठामः, तिष्ठति तिष्ठति इत्युक्ते कस्य प्रतीक्षामपि कृत्वा इत्यर्थः भवति। तत्र एवं भवति। तदनन्तरं पुनः शपति, तत्रापि एक ईप्स्यमानः थर्ड् पर्सन् भवति, तत्र भवति। तर्हि एतादृशसन्दर्भेषु एतेषां योगे तत्र किं भवति? ईप्स्यमानः ज्ञापनार्थक ज्ञप् धातु, ज्ञापनार्थक ज्ञप् धातोः निष्पन्नः शब्दः। तस्य सन्नन्ते ञीप्स्य ञीप्स इति भवति। ज्ञप् धातोः सन्नन्ते किं भवति? ञीप्स इति भवति। ञीप्स इत्यस्मात् तत्र किं भवति? लृट् लकारः, तस्य स्थाने शानच् प्रत्ययः भूत्वा स्या इति लृट् लकारस्य स्या इति आदेशः भवति। स्यतासील् ऋलुटोः इति नियमः। स्यतासील् ऋलुटोः इति नियमानुसारं तत्र स्या भवति चेत् तत्र ज्ञप् धातु तस्य सन्न ञीप्स इति शब्द इति भवति सन्नन्तरूपं। ञीप्स इत्यस्मात् लृट् लकारः, लृट् लकारस्य अर्थे तस्य स्थाने शानच् प्रत्ययः भवति। शानच् प्रत्ययः भवति, स्या इति प्रत्ययः अपि भवति। तर्हि ञीप्स स्या अनन्तरं शानच् ञीप्स्यमान इति तत्र तस्य शब्दस्य विवरणमस्ति। ञीप्स्यमान इति तत्र एवमस्ति। येषां प्रयोगे इत्यर्थः। ञीप्स्यमानः इत्युक्ते तस्य अर्थः सिद्धान्तकौमुद्यां दत्तमस्ति, भवन्तः पश्यन्तु। बोधयितुम् इष्टः इति अर्थः। येषां प्रयोगे इत्युक्ते श्लाघ क्नुङ्स्थाशपां प्रयोगे बोधयितुम् इष्टः इत्युक्ते ञीप्स्यमानः यं बोधयितुम् इच्छति सः किं भवति? सम्प्रदानं स्यात्, तस्य सम्प्रदानसंज्ञा स्यात् इत्यर्थः। ञीप्स्यमानः बोधयितुम् इष्टः इति अस्ति। तत्र वयम् एकवारम् अत्रापि पश्यामः। श्लाघ क्नुङ्स्थां शपां ञीप्स्यमानः इति अस्ति। तत्र पश्यतु। श्लाघ ह्नुङ् स्था शप इत्येतेषां ईप्स्यमानः यः तत्कारकं ईप्स्यमानः यः अर्थः तत्कारकं सम्प्रदानसंज्ञं स्यात् इति तत्र काशिकाग्रन्थे एवमस्ति। अन्य उदाहरणानि अपि सन्ति। वयं सिद्धान्तकौमुदी मध्ये वयं दृष्टवन्तः। सिद्धान्तकौमुद्यां येषां प्रयोगे तत्र बोधयितुम् इष्टः सम्प्रदानं स्यात् इति तत्र सूत्रार्थः दत्तः अस्ति। तर्हि सूत्रार्थः स्पष्टः अस्ति। किं भवति सूत्रार्थः? येषां धातूनां प्रयोगे श्लाघ् हृङ् ष्ठा अनन्तरं शप एतेषां धातूनां प्रयोगे किं भवति? ईप्स्यमानः यः बोधयितुम् इष्टः यः अर्थः तस्य सम्प्रदानसंज्ञा भवति। सम्प्रदानसंज्ञा भवति चेत् तस्मात् चतुर्थी सम्प्रदाने चतुर्थी इति सूत्रेण तत्र चतुर्थी विभक्ति भवति इति अस्ति। तत्र एवं तत्र
सूत्रस्य अर्थः। सूत्रार्थौ अनन्तरं वयं कानिचन उदाहरणानि दत्तानि सन्ति तत्र। गोपी स्मराद् कृष्णाय श्लाघते इति प्रथमम् उदाहरणं। तत्र सर्वम् उदाहरणानि एवमेवमस्ति। गोपी 4 उदाहरणानि एकेन वाक्येन तत्र दत्तानि सन्ति। तत्र किं किम् अस्ति? गोपी स्मरात् कृष्णाय श्लाघते इति एकम् उदाहरणं। गोपी स्मरात् कृष्णाय हृते इति द्वितीयम् उदाहरणं। गोपी कृष्णाय तिष्ठते इति तृतीयम् उदाहरणं। गोपी स्मरात् कृष्णाय शपते इति चतुर्थम् उदाहरणम्। इति वस्तुतः 4 उदाहरणानि अपि एकेन वाक्येनैव तत्र दत्तमस्ति। तथा अस्माभिः तद् तथा द्रष्टव्यमस्ति अस्माभिः। तत्र 4 वाक्यानि करणीयानि। तत्र किं किं भवति, कानि वाक्यानि भवन्ति? गोपी स्मरात् कृष्णाय श्लाघते, गोपी स्मरात् कृष्णाय हृते, गोपी स्मरात् कृष्णाय तिष्ठते, गोपी स्मरात् कृष्णाय शपते वा इति तत्र एकैकस्य। वस्तुतः गोपिका किं वदति? तत्र विरहवेदनां कृष्णं बोधयति इति वस्तुतः एतेषां। पश्यतु, तत्र एतस्य बालमनोरमायां तत्र अर्थः दत्तः अस्ति। मन्मथपीडावशात् गोपी आत्मस्तुत्या विरहवेदनां तत्र बोधयति इत्यर्थः। तत्र एवमस्ति। मन्मथपीडावशात् गोपी विरहवेदनाम् अनुभवति। विरहवेदनया किं करोति? गोपी आत्मस्तुतिं करोति सा। परन्तु तत्किम् उद्देशः कः अस्ति? स्वविरहवेदनां कृष्णं बोधयति इत्यर्थः। तदेव गोपी स्मरात् कृष्णाय श्लाघते इति भवति। स्वयं श्लाघनं करोति सा। अहं भवतः कृते कियत् प्रतीक्षां करोमि इत्यादिकं स्वयं सा किं करोति? श्लाघनं करोति। यदि कृष्णस्य श्लाघनं भवति चेत् तत्र किं भवति? कृष्णाय इति न भवति पुनः। तत्र किं भवति? कृष्णं श्लाघते इति भवति। कृष्णं श्लाघते इति भवति। तत्र द्वितीया भवति। अत्र किं करोति? आत्मस्तुतिं करोति सा। आत्मस्तुतिं करोति चेदपि तस्याः उद्देशः कः अस्ति? तस्याः उद्देशः तु स्वस्य विरहवेदनां कृष्णाय सा बोधयितुमिच्छति। स एव तस्याः आशयः, तस्य वाक्यस्य आशयः एवमस्ति। तर्हि सा मन्मथपीडावशात् गोपी आत्मस्तुत्या विरहवेदनां कृष्णं बोधयति इत्यर्थः। तदेव द्वितीयं वाक्यं तत्र पठतु। कृष्णस्यैव स्तुत्यत्वे तु द्वितीया एव इत्याहुः। तत्र किं भवति? यदि कृष्णस्य स्तुतिं करोति इति चिन्तयतु। कृष्णस्य स्तुतिं करोति चेत् तत्र द्वितीया भवति। कारणं कृष्ण गोपी तत्र कथं भवति वाक्यं? गोपी स्मरात् कृष्णं श्लाघते इति भवति। कृष्णाय श्लाघते इति प्रयोगः न भवति तत्र। तस्मात् तत्र एतद् अस्माभिः अवगन्तव्यं। तत्र आत्मस्तुत्या विरहवेदनां कृष्णं बोधयति इत्यर्थः। अत्र ज्ञीप्स्यमानः कृष्णः। अस्मिन् वाक्ये ज्ञीप्स्यमानः कृष्णः इत्युक्ते बोधयितुम् इष्टः। गोपी कं बोधयितुम् इच्छति? गोपी कृष्णं बोधयितुम् इच्छति। तर्हि अत्र बोधयितुम् इष्टः कृष्णः इत्युक्ते ज्ञीप्स्यमानः कृष्णः इत्यर्थः। ज्ञीप्स्यमानः कृष्णः अस्ति इति कृत्वा तस्मात् संप्रदानसंज्ञा अस्ति इति कृत्वा चतुर्थी संप्रदाने इति तत्र चतुर्थी विभक्ति कृष्णाय इति तत्र प्रयोगः भवति। तदेव कृष्णाय श्लाघते इति अस्ति। एवमेव तत्र एवमस्ति। कृष्णस्य अनेक गोपिकाः सन्ति, पत्न्यः सन्ति इति एवमस्ति। तर्हि किं करोति? गोपी किं करोति? एकं पत्नीं किञ्चित् अपनीय स्वस्य कृष्णस्य उपरि यः आशयः अस्ति स्व आशयं तत्र दर्शयति। इत्युक्ते अहं भवन्तं स्निह्यामि इति, भवति स्निह्यामि इति स्व आशयं
सा कथं दर्शयति? गोपी स्मरात् कृष्णाय हृणुते इति द्वितीयं वाक्यं। गोपी स्मरात् कृष्णाय हृणुते। हृणुते इत्युक्ते अपनयति इति अर्थः। कृष्णाय अपनयति। कृष्णाय किम् अपनयति? यदि सपत्नी अस्ति, सपत्नी अस्ति, अन्या गोपी अस्ति, अन्या कापि कामिनी अस्ति कृष्णस्य, तां किं करोति? अपनयति। क्षुपाना। यदा तत्र एवमस्ति, सपत्नी अपनयनेन स्व आशयं कृष्णं बोधयति इत्यर्थः। सपत्नी अपनयनेन किं करोति? स्व आशयं श्रीकृष्णस्य उपरि गोपिकायाः यः विचारः, यः आशयः अस्ति, प्रेमसङ्कल्पः अस्ति, तम् आशयं बोधयति इत्यर्थः। तद् अन्यप्रकारेण बोधयति। किं कथं प्रबोधयति? अपरा गोपी आगता, ताम् अपनयति कृष्णस्य पुरतः। तदनन्तरं तस्य आशयः इति स्वस्य स्वस्य प्रेमभावं दर्शयति गोपी कृष्णं प्रति इति तस्य अर्थः। तर्हि हृणुते इति प्रयोगः तत्र कृतः अस्ति। तर्हि तस्य वाक्यस्य आशयः एवम् अस्ति, सपत्नी अपनयनेन गोपी तत्र किं करोति? स्व आशयं कृष्णं बोधयति इत्यर्थः। कृष्णं बोधयति इत्यर्थः। तत्र सपत्नी अपनयनेन स्व आशयं कृष्णं बोधयति। अपनयनमिति हृणुते इति। हृणुते इति अत्र दत्तमस्ति। हृणुते इत्यस्य हृणुङ् धातु, हृणुङ् धातु अपनयने इत्यर्थे हृणुङ् धातोः प्रयोगः हृणुते इति तत्र प्रयोगः भवति। तत्र हृणुङ् धातु अनुदात्तङ्गित आत्मनेपदम् इति आत्मनेपद धातु भवति हृणुते। तदनन्तरं पुनः किं भवति? तिष्ठते इति अस्ति। तिष्ठते इत्युक्ते किमस्ति? गोपी वारं वारं यदा यदा वयम् अहं गच्छामि अहं गच्छामि अहं गच्छामि इति वदति, परन्तु न गच्छति, तत्रैव तिष्ठति। तादृशमपि भवति यदि अस्माकं कोऽपि प्रियः अस्ति, यदा अथवा गन्तुं मनः न भवति तस्य सकाशात्, यदि तादृशसन्दर्भे अहं गच्छामि इत्युक्त्वा तत्रैव तिष्ठति, न गच्छति, बहु समयानन्तरं गच्छति। तर्हि तत्र मया गन्तव्यमस्ति, तत्र मया गन्तव्यमस्ति इत्युक्त्वा तथापि पुनः तत्र तिष्ठति इत्यर्थः। तत्र किमस्ति? गन्तव्यमित्युक्तेपि स्थित्या स्वप्रेमभावं कृष्णं बोधयति इत्यर्थः। गन्तव्यमित्युक्तेपि स्थित्या स्व आशयं कृष्णं बोधयति इत्यर्थः। गोपी स्मरात्, तत्र सर्वत्र एतदस्ति, मन्मथपीडावशात् गोपी गन्तव्यमित्युक्तेपि स्थित्या स्व आशयं कृष्णं बोधयति इत्यर्थः। तत्र तिष्ठति इत्यस्य आशयः एषः। तत्र अर्थात् वारं वारं मया गन्तव्यं गन्तव्यं गन्तव्यम् इति वदति, तदनन्तरं न गच्छति, तत्रैव तिष्ठति, तत्रैव तिष्ठति। तस्य आशयः कः? तस्य एक एव आशयः, अर्थात् तस्य उपरि तस्याः प्रेमभावः, तेन कारणेन सा तिष्ठति तत्र वारं वारम् उक्त्वापि। तदेव अस्ति गन्तव्यमित्युक्तेपि स्थित्या स्व आशयं कृष्णं बोधयति इति। गोपी स्मरात् कृष्णाय तिष्ठति, गोपी स्मरात् कृष्णाय तिष्ठते इति तत्र अस्ति। तत्र एवमस्ति, तत्र एकक्षणम्, एतदेकं सूत्रं भवन्तः पश्यन्तु। यदा मूलतः स्था धातुः अस्ति, तत्र स्था धातोः प्रयोगः, स्था धातु परस्मैपदी अस्ति, तर्हि तिष्ठति इति प्रयोगः भवति खलु। तिष्ठति इति प्रयोगः भवति, परन्तु तत्र किं भवति? प्रकाशनस्थेयाख्ययोश्च इति सूत्रं। प्रकाशनस्थेयाख्ययोश्च इति सूत्रेण तत्र किं भवति? यत्र स्पष्टरूपेण स्वमतप्रदर्शनं, विवादे निर्णयप्रदर्शनम् इत्यादि अर्थेषु स्था धातोः प्रयोगे आत्मनेपदप्रयोगः भवति। स्था धातोः प्रयोगः आत्मनेपदी भवति इति तत्र किं भवति? तिष्ठते इति आत्मनेपद इति भवति। तत्र यदा उभयत्रापि तस्य प्रयोगे एवं भवति। पश्यतु, तत्र यदा क्लियरिंग एक्सप्लेनिंग ऑन ओपिनियन इति एकः विषयः, पुट्टिंग एंड एंड टू ए क्वेश्चन इति, तत्रापि
उभयत्रापि वस्तुतः यदि एतादृशार्थे स्ताधातोः प्रयोगः भवति तर्हि तस्मात् किं भवति आत्मनेपदप्रत्ययः भवति तिष्ठते इति भवति तत्र प्रकाशनं नाम स्व अभिप्राय कथनं स्थेयस्य आख्या स्थेयाख्या तिष्ठस्त्यस्मिन्निति स्थेयः विवादपदनिर्णेता लोके स्थेयः इति प्रसिद्धः यत्र विवादविषयः भवति तस्य निर्णेता स्थेयः इति उच्यते यत्र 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 तादृश कुत्रचित् बहु कस्मिंश्चित् विषये विवादः भवति तर्हि तत्र एकत्र निर्णयता भवति सः एतस्य एवं निर्णयः इति यदा कर्णार्जुनानुवादः द्रोणे तिष्ठते इत्युक्ते कर्णार्जुनवादे द्रोणः निर्णयं करोति इत्यर्थः कर्णार्जुनवादः द्रोणे तिष्ठति इति इत्युक्ते तिष्ठते इति कर्णार्जुनवादे द्रोणः निर्णयं करोति इत्यर्थः गोपी स्वस्य मनसः हेतुः कृष्णस्य समीपे प्रकटीकरोति इत्यर्थः गोपी कृष्णाय तिष्ठते इति अस्ति गोपी कृष्णाय तिष्ठते इति अस्ति तस्य आशयः एतत् अर्थद्वये स्थाधातोः आत्मनेपदी प्रयोगः भवति स्वमतप्रदर्शनम् अनन्तरम् अविवादे निर्णयप्रदर्शनम् इति अर्थद्वये स्थाधातोः प्रयोगे आत्मनेपदं भवति इति वक्तव्यमासीत् तदर्थम् अहम् अत्र आगतवान् पुनः वयं प्रतिगच्छामः तत्रैव अस्माकं विषयः स्नाघस्ताशपां कीप्स्यमानः तत्र तर्हि स्पष्टम् अभवत् इदानीं गन्तव्यम् इत्युक्तेपि स्थित्या स्व आशयं कृष्णं बोधयति इत्यर्थः तत्र एतत् दत्तमस्ति प्रकाशनस्थेयाख्ययोश्च इति आत्मनेपदम् अत्र आत्मनेपदं भवति तर्हि इदानीं किं किम् अभवत् तत्र प्रथमं तत्र श्लाघते तदनन्तरं घ्नुते तदनन्तरं पुनः तिष्ठते इति अभवत् अन्तिममस्ति शपते शप उपालम्भने शप उपालम्भे इति धातु अस्ति शप उपालम्भे इति धातु तत्र एकक्षणम् भवन्तः जानन्ति सामान्यतः धातुं तथापि शप धातु अस्ति शप शप उपालम्भे इति अस्ति शप आक्रोशे इत्यादिषु अर्थेषु तत्र एतदस्ति अत्र आक्रोशे इति शप उपालम्भे इति कुत्र अस्ति रे दृश्यते अहं तत् किञ्चित् द्रष्टुं प्रयत्नं कृतवान् तत्र समयः आगच्छति आक्रोशे इत्येव दृश्यते अत्र उपालम्भे इति वस्तुतः शपधातोः प्रयोगः उपालम्भार्थे भवति तदेव अत्र दत्तमस्ति भवन्तः द्रष्टुं पश्यतु अत्र शप उपालम्भे इत्येव अस्ति परन्तु तत्र धातुपाठे किञ्चित् आक्रोशे इति अर्थः दत्तः अस्ति न जानामि अस्तु शप उपालम्भे शपते इति अस्ति उपालम्भेन स्व आशयं कृष्णं बोधयति इत्यर्थः उपालम्भेन स्व आशयं कृष्णं बोधयति इत्युक्ते कः अर्थः गोपी स्मरात् कृष्णं शपते शपते इति एवमस्ति शपते इति यदा यदा तत्र एवं बुद्ध्या तस्य शापः इति न भवान् दुष्टः अस्ति भवान् एतादृशः अस्ति मयि न प्रणयं करोति इत्यादि इत्यादि वाक्यानि भवन्ति तत्र प्रेमपूर्वक शापः अस्ति न तु यदा दुर्वासा ऋषेः शापः इव भवन्तः भस्मीभूताः भवन्तु इति शापः नास्ति अत्र अत्र केवलं एषा स्व आशयं बोधयति तस्याः प्रेमभावं बोधयति इत्येव तत्र अर्थः उपालम्भेन तत्र किं भवति उपालम्भेन स्व आशयं कृष्णं बोधयति इत्यर्थः
इति यत्र प्रेमभावेन भवान् दुष्टः अस्ति, भवान् एतदस्ति, भवान् तदस्ति इत्यादि इत्यादि वचनानि यत् कथयन्ति इति तस्य आशयः। एवं तत्र श्लाघते, हृणुते, तिष्ठते, अनन्तरं शपते एतेषां प्रयोगे तत्र किं भवति? ज्ञिप्स्यमानः इत्युक्ते बोधयितुम् इष्टः। तत्र सर्वत्र कृष्णः अस्मिन् उदाहरणे बोधयितुम् इष्टः। तस्मात् कृष्ण शब्दात् तत्र किं भवति? सम्प्रदानसंज्ञा भवति। चतुर्थी सम्प्रदाने इति सूत्रेण तत्र किं भवति? चतुर्थी विभक्ति भवति इति एतस्य सूत्रस्य आशयः। तत्र एवमस्ति। एतावदेव तस्य सूत्रस्य विवरणमस्ति। तत्र सरलमस्ति। सूत्रार्थः अपि ज्ञातवन्तः। पदकृत्यं दर्शयति। पदकृत्यं दर्शयति तत्र किमस्ति? ज्ञिप्स्यमानः इति किमर्थम् इति पदकृत्यं दर्शयति। तत्र पदकृत्ये तत्र एवमस्ति। पश्यतु, देवदत्ताय श्लाघते पथि इति अस्ति। तत्र देवदत्ताय श्लाघते पथि इति तत्र प्रत्युदाहरणम् अस्ति। अत्र किमस्ति? तत्र देवदत्तः ज्ञिप्स्यमानः अस्ति। देवदत्तः ज्ञिप्स्यमानः अस्ति। देवदत्तः ज्ञिप्स्यमानः अस्ति इति कृत्वा देवदत्तशब्दात् चतुर्थी विभक्ति अस्ति। तत्र सम्प्रदानसंज्ञा भूत्वा देवदत्ताय इति। मार्गः पथि इति। मार्गे देवदत्तं किमपि बोधयितुं श्लाघते इति विषयः, सन्दर्भः एषः। तादृशः कश्चन सन्दर्भः अस्माभिः द्रष्टव्यः। तत्र एवमस्ति। तर्हि देवदत्तः ईप्स्यमानः अस्ति, मार्गः नास्ति। मार्गः तु तस्य सन्दर्भः, तत्र आधारः। मार्गः तु आधारः। मार्गः एतद् नास्ति। मार्गः अत्र ईप्स्यमानः नास्ति। मार्गं बोधयितुं कोऽपि न इच्छति। मार्गे देवदत्तं बोधयितुम् इच्छति। तस्मात् देवदत्तः ज्ञिप्स्यमानः, तस्मात् सम्प्रदानसंज्ञा भवति। यदि ज्ञिप्स्यमानः इति शब्दः नास्ति तर्हि किं भवति? श्लाघ क्नुङ्स्तां शपां तत्र किं भवति? सम्प्रदानं स्यात् इति भवति। येषां धातूनां प्रयोगे सम्प्रदानं भवति इति। अर्थात् तत्र यं बोधयितुम् इच्छति तस्मादपि सम्प्रदानं भवति। यस्मिन् आधारे तत् कार्यं भवति तस्य आधारस्यापि सम्प्रदानसंज्ञा भवति। तर्हि आधारसम्प्रदानसंज्ञा न भवेत्। आधारस्य सम्प्रदानसंज्ञा व्यावृत्ति भवेत् इति कृत्वा सूत्रे ईप्स्यमानः इति पदस्य प्रयोगः आचार्येण कृतः। तर्हि एतदेव तस्य दलप्रयोजनम् अथवा पदप्रयोजनं तत्र एवमस्ति। ईप्स्यमानः इत्यनेन केवलं बोधयितुमिष्टः, तस्मादेव सम्प्रदानसंज्ञा भवति। तस्य आधारस्य सम्प्रदानसंज्ञा न भवेत्। तस्य आधारस्य सम्प्रदानसंज्ञा न भवेत्। तस्मादेव पथिन् शब्दात् तत्र किं न भवति? पथिन् शब्दात् तत्र सम्प्रदानसंज्ञा न भवति। तस्मात् अधिकरणसंज्ञा भवति। तस्मात् आधारः अधिकरणम् इति सप्तमी विभक्तिरपि तत्र सप्तम्यधिकरणे च इति भवति इति अस्माभिः तत् ज्ञातव्यम्। ईप्स्यमानः इति दलस्य प्रयोजनम् एतदस्ति। केवलं बोधयितुं यः इष्टः तस्मात् सम्प्रदानसंज्ञा भवति, तस्य सम्प्रदानसंज्ञा भवति, न तु तस्य आधारस्य सम्प्रदानसंज्ञा न भवति इत्यर्थः। इति एतावत् तस्य विवरणमस्ति। एतेन विवरणेन सह एतत् सूत्रम् इदानीम् अत्र समाप्तम्। तदनन्तरं पुनः अग्रिमं सूत्रमस्ति धारेः उत्तमर्णः इति। धारेरुत्तमर्णः इति अग्रिमं सूत्रम्। धारेरुत्तमर्णः तत्र एवमस्ति। तत्र शब्दद्वयमस्ति। के शब्दाः? धारेः इति अस्ति, अनन्तरम् उत्तमर्णः इत्यपि अस्ति इति शब्दद्वयं। तत्र धारेः इति, धारेः इत्यस्य कः अर्थः? तत् षष्ट्यन्तं पदमस्ति। धारेः इत्युक्ते यः धारणं करोति, धारेः इति धारयतेः प्रयोगे इत्यर्थः। एकक्षणम्, षष्ठी अस्ति तत्र। धारेः प्रयोगे इत्यर्थः। धारेः इति षष्ठी एकवचनं। धारेः प्रयोगे, धारेः प्रयोगे इत्युक्ते धारयतेः प्रयोगे इत्यर्थः।
धारयतेः प्रयोगे इति कः धातुः अस्ति तत्र? धारयति इत्यत्र धृ इति अस्ति खलु? धृ इति वयं पश्यामः। धृन्यधारणे इति अस्ति तत्र, पश्यतु। धरति इति धृन्यधारणे इति तत्र भवति। तत्र एवमस्ति, तस्य इतोपि एकक्षणम्। एवमेव अस्ति तत्र धृन्यधातु तस्य प्रयोगे धारयति इति प्रयोगः भवति। तत्र एवमस्ति, धारी इति भवति चेत् णिच् अर्थात् धृधातोः णिचि किं रूपं भवति? णिच् प्रत्यये सति एतद् उभयपदी अस्ति, धरति इत्यपि अस्ति, धरते इत्यपि रूपमस्ति। एतद् धातुपरिचयः तु अस्ति। तस्मात् किं भवति तत्र? धारी इति तस्य निजन्तधातुः, ण्यन्तधातुः धृ इत्यस्मात् णिच् प्रत्ययः भवति। णि इत्यस्मात् धृ इत्यस्मात् णिच् प्रत्ययः भवति चेत् किं रूपं भवति तत्र? धारी इति भवति खलु? धारी इति भवति। धृ णिच् इति धारयति इति। कथं भवति? धृ इति अस्ति, तस्मात् णिच् प्रत्ययः प्रयोजकक्रिया इति णिच् प्रत्ययः भवति चेत् एतद् रूपम् एवं भवति, णिच् प्रत्ययः। तस्मात् किं भवति? धारी इति भवति। राइट, धारी इति अस्ति। धारी इत्यस्मात् पुनः प्रथमपुरुष एकवचने किं रूपं भवति? धारयति इति रूपं भवति। एवं भवति एतस्य धारयतेः प्रयोगे इति। अर्थात् तत्र धारेः इत्युक्ते धारयति इति शब्दस्य प्रयोगे इत्यर्थः, इति क्रियापदस्य प्रयोगे इति तस्य आशयः। तदनन्तरं पुनः किमस्ति तत्र? द अस्ति, अनन्तरम् उत्तमर्णः इति प्रयोगः अस्ति। उत्तमं ऋणं यस्य सः इति उत्तमर्णः इति अस्ति। उत्तमं ऋणं यस्य सः इति उत्तमर्णः इति शब्दः। उत्तमं ऋणं यस्य इति तत्र पश्यतु, मनोरमायामपि तत्र दत्तमस्ति। तत्र पश्यतु, एतदस्ति उत्तमर्णः नाम किमस्ति? यदा ऋणम् इति शब्दः अस्ति, ऋणम् इत्युक्ते कः अर्थः? अन्यस्वामिकं द्रव्यं नियतकाले पुनरर्पणबुद्ध्या गृहीतं ऋणम् इत्युच्यते। बहूनां पुनरर्पणबुद्धिः न भवति इति कृत्वा बैंक जनाः जप्ति इत्यादिकं कुर्वन्ति। तद् वस्तुतः स्वामिकं द्रव्यम्, अन्यस्वामिकं द्रव्यमस्ति। अन्यस्वामिकं द्रव्यं किमर्थं स्वीकरोति? अन्यस्वामिकं द्रव्यं नियतकाले पुनरर्पणबुद्ध्या गृहीतं ऋणम् इत्युच्यते। तत्र ऋणस्य गृहीता अधमर्णः, अनन्तरं ऋणस्य अर्पयिता धनस्वामी उत्तमर्णः इति अस्ति। यदा तत्र एवमस्ति, प्रतिमासम् अशीतिभागादिवृद्ध्या उत्तमम् अधिकतां प्राप्तं ऋणं यस्य इति विग्रहः इति। तस्य शास्त्रसिद्धान्तानुसारं ऋणस्य सम्प्रदायः कथं भवति इत्यपि दत्तं। प्रतिमासम् अशीतिभागादिवृद्ध्या उत्तमम् अधिकतां प्राप्तं धनं ऋणम् इति यस्य इति विग्रहः। त्यजतु, एतत् सर्वत्र एवं भिन्नभिन्नविवरणानि भवन्ति। वस्तु नाम यदा ऋणम् इति, यः ऋणस्य गृहीता सः अधमर्णः, यः ऋणं ददाति अर्पयिता सः उत्तमर्णः इति तस्य वाक्यस्य शब्दस्य अर्थः। तर्हि एवं शब्दद्वयम् अत्र अस्ति, धारेः अनन्तरम् उत्तमर्णः इति शब्दद्वयं। तर्हि षष्ठी एकवचनम्, उत्तमर्णः इति प्रथमा एकवचनं। तत्र धारयतेः प्रयोगे उत्तमर्णः यः अर्थः तत्कारकं सम्प्रदानसंज्ञं स्यात्। अर्थात् यत्र उत्तमर्ण अधमर्णयोः विषयः, तत्र धारयति इति क्रियापदेन
प्रयोगं करोति। यदा एवमस्ति, भक्ताय धारयति मोक्षं हरिः इति तत्र एकम् उदाहरणम् अस्ति। भक्ताय धारयति मोक्षं हरिः इति एकं वाक्यं। सूत्रार्थः स्पष्टः। धारयतेः प्रयोगे, धारयतेः निच् प्रत्ययान्त धृङ् धातोः प्रयोगे उत्तमर्णः सम्प्रदानसंज्ञः स्यात् चतुर्थी सम्प्रदाने इति। तस्मात् किं भवति, चतुर्थी विभक्ति भवति इति तत्र आशयः। तत्र एवमस्ति, पश्यतु, तत्र भक्ताय धारयति मोक्षं हरिः इति अस्ति। अत्र किं भवति, भक्तः उत्तमर्णः। पश्यतु, एतत् किञ्चित् विचित्रमस्ति। हरिः अधमर्णः भवति। किमर्थं, भक्तस्य सर्वदा भगवान् अधमर्णः एव भवति, भक्तः सर्वदा उत्तमर्णः भवति, तत्र संशयः नास्ति। तदेव तोयं वा पत्रं वा यद्वा किञ्चित् समर्पितं भक्त्या तदृणं मत्वा देवो निःश्रेयसमेव निष्क्रयं मनुते इति तत्र कश्चन पुराणश्लोकः अस्ति। यदा भक्त्या किं भवति, भक्तस्य निरन्तरभक्त्या देवः अधमर्णः भवति, भक्तः उत्तमर्णः भवति इति अस्ति तत्र। तदेव तत्र उक्तमस्ति। पश्यतु, भक्ताय धारयति मोक्षं हरिः इति। हरिः भक्ताय मोक्षस्य धारणं करोति इत्यर्थः। अर्थात् मोक्षरूपं ऋणम् अस्ति तस्य, कारणं तद् देयमेव भवति तस्मै इति। तत्र भक्तः अस्मिन् वाक्ये धारयति इति प्रयोगः। तत्र भक्तः हरिः तत्र कर्ता, हरिः प्रयोजककर्ता, हरिः धारयति। किं धारयति, अत्र मोक्षं धारयति। कस्मै, भक्ताय मोक्षं धारयति इति तस्य वाक्यस्य अर्थः। तत्र हरिपूजां करोति, तत्र भक्तिपूर्वकं समर्पणं करोति, भगवान् तस्य ग्रहणमपि करोति, तदनन्तरं भक्तस्य ऋणी भवति, भगवान् भक्तस्य ऋणी भवति। तदेव तत्र तोयं वा पत्रं वा इति मया उक्तं। यद्वा किञ्चित् समर्पितं तदृणं मत्वा देवो निःश्रेयमेव निष्क्रयं मनुते इति अस्ति। भक्तस्य कृते ऋणमिति तत्र निष्क्रय मोक्षं धारयति इत्युक्ते तत्र तदेवमेव भवति इति तस्य आशयः। तर्हि अत्र अस्मिन् वाक्ये इदानीं समन्वयं कुर्मः। अस्मिन् वाक्ये धारयति इति प्रयोगः, धृञ्धातोः निजन्तप्रयोगः तत्र अस्ति, धारयति इति अस्ति। तर्हि धारयतेः प्रयोगे अत्र उत्तमर्णः अपि अस्ति, अधमर्णः अपि अस्ति। उत्तमर्णः अस्ति, तत्र कः अस्ति, धारेरुत्तमर्णः। धारयतेः प्रयोगे उत्तमर्णः उक्तसंज्ञः स्यात् इति। उत्तमर्णः अत्र भक्तः अस्ति, उत्तमर्णः अत्र भक्तः अस्ति। किमर्थम् इत्युक्ते हरिपूजां कृत्वा भक्तः इदानीम् उत्तमर्णः जातः, हरिः इदानीम् अधमर्णः जातः, भगवान् अधमर्णः जातः भक्तस्य भक्त्या। तर्हि भक्तः अत्र उत्तमर्णः। तेन कारणेन तत्र किं भवति, भक्तशब्दात् तस्य सम्प्रदानसंज्ञा भवति, सम्प्रदानसंज्ञा भवति इति कृत्वा तत्र चतुर्थी सम्प्रदाने इति चतुर्थी विभक्ति भवति। भक्ताय धारयति मोक्षं हरिः इति अस्ति। उत्तमर्णादेव एषा संज्ञा भवति। तत्र पश्यतु, देवदत्ताय शतं धारयति कश्चन यज्ञदत्तः, देवदत्ताय शतं धारयति यज्ञदत्तः। तत्रापि एतलौकिकवाक्यमस्ति, देवदत्ताय शतं धारयति यज्ञदत्तः ग्रामे इति वाक्यं। तत्र ग्रामे इति वाक्यं देवदत्ताय पदकृत्यं दर्शयति। देवदत्ताय शतं धारयति, तत्र देवदत्तः उत्तमर्णः, कश्चन यज्ञदत्तः अधमर्णः। यज्ञदत्तः
देवदत्ताय शतं धारयति इत्युक्ते तस्य शतस्य ऋणी अस्ति सः, शतस्य ऋणी अस्ति सः इत्यर्थः। कः शतस्य ऋणी अस्ति? देवदत्त, यज्ञदत्तः। कस्मै? देवदत्ताय। परन्तु तत्र पश्यतु, तत्र उत्तमर्णः देवदत्तः, उत्तमर्णः देवदत्तः इति अस्ति। यदि सूत्रे उत्तमर्णः इति प्रयोगः नास्ति तर्हि किं भवति? धारयतेः प्रयोगे सम्प्रदानसंज्ञा इति भवति। इत्युक्ते उत्तमर्णः अपि सम्प्रदानसंज्ञा भवति, तस्य आधारस्यापि सम्प्रदानसंज्ञा भवति। अत्र उत्तमर्णस्यैव सम्प्रदानसंज्ञा अस्ति, न तु तस्य आधारस्य, न तु तस्य आधारस्य। तस्मात् आधारस्य सम्प्रदानसंज्ञा न भवेत् इति कृत्वा तत्र किम् अस्ति? तत्र एतस् विशेषपदम् अस्ति, तत्र उत्तमर्णः इति। उत्तमर्णः इति पदस्य प्रयोजनं तत्। तस्मात् ग्रामः तत्र आधारः अस्ति, आधारः अस्ति इति कृत्वा अधिकरणमस्ति, तस्य सम्प्रदानसंज्ञा न भवेत्। तस्मात् सम्प्रदानसंज्ञा न भवेत् इति कृत्वा तत्र किमस्ति? उत्तमर्णः इति शब्दस्य तत्र प्रयोगः। तत्र एवं तस्य पदकृत्यमपि तत्र दर्शितम्। एवं तत्र एतस्य उदाहरणं तथा एतस्य प्रत्युदाहरणम् इति उभयमपि तत्र दर्शितम्। अहं चिन्तयामि एतावत् एतस्य विवरणं पर्याप्तं भवति इति अहं पश्यामि। वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति इदानीं तत्र एतदेव अस्ति। अत्र बालमनोरमायां यत्किमपि मया उक्तं तत्सर्वम् अत्र तदेव अस्ति। पश्यतु, एतदेव किञ्चित् एकवारं पठित्वा अग्रे गच्छामः। भक्तसम्बन्धी यः मोक्षः अपरिमित नित्यसुखविशेषः, मोक्षः नाम अपरिमित नित्यसुखविशेषः, तं धारयति इत्यर्थः। धरते मोक्षः, अवतिष्ठते इत्यर्थः। तं प्रेरयति, धारयति, अवस्थापयति यावत्। पूजयन् हि भक्तः तुलसीदलादिद्रव्यं प्रयच्छति, तच्च गृह्णन् तुष्टो हरिः तत् प्रदत्तद्रव्यं मोक्षदानेन निष्क्रीणाति। यदा स्वीकरोति तुलसीदलादिकं, तदनन्तरं मोक्षरूपेण तत् प्रत्यर्पणीयं भवति। कारणं तद् एवं फ्री नास्ति, भक्तिः अपि फ्री नास्ति, भक्तिरपि तत्र पश्यतु भो, यदा मम कदाचित् एवं भवति, संशयः भवति, यदा वयं मन्दिरादिकं गत्वा तत्र पायसप्रदानं कुर्मः, लड्डुकं मोदकमिदिकं ददामः, भगवतः कृते प्रसादं कृत्वा पुनः वयमेव खादामः, तत् प्रतिस्वीकृत्य वयमेव खादामः। अनन्तरं प्रसादरूपेण यत्किमपि ददाति तत् अस्मत्प्रियमेव ददाति, भगवत्प्रियता इति अहं न पश्यामि। अनन्तरम् एकदिनं भगवान् यदि स्वयं खादितुम् आरम्भं करोति चेत् 50% भक्तानां प्रसाददानं तु समाप्तं भवति। तद् भगवन्नाम्ना स्वीकृत्य वयम् आनन्देन स्वीकुर्मः, तत्र एतदस्ति। तर्हि एतत् सर्वं प्रत्यर्पयति, प्रतिप्राप्नोति इति कृत्वा एव एतत् सर्वं भवति। तर्हि मन्दिरात् यदा तत्र पूजादिकं कर्तुं धनं दत्त्वा प्रसादं यदि प्राप्नोति, प्रथमम् एकवारं पश्यति दत्तधनस्य पर्याप्तमात्रं प्रसादं प्राप्तमस्ति वा। यदि न प्राप्तं चेत् अरे अत्र बहु न्यूनमेव यच्छन्ति इति वदन्ति। एतत् सर्वं मम जीवनानुभवेन अहं श्रुतवान्, दृष्टवान् च, तस्मादेव एतदुक्तवान्। अस्तु नाम तत्र पश्यतु, तदाहुः पौराणिकाः तोयं वा पत्रं वा यद्वत् किञ्चित् समर्पितं भक्त्या तत्र तदृणं मत्वा देवो निःश्रेयसमेव निष्क्रियं मनुते इत्यादि। तत् मया पूर्वमुक्तं तदेव अस्ति। तथा च अत्र भक्तस्य ऋणदातृत्वेन उत्तमर्णत्वात् सम्प्रदानत्वं सम्बन्धं षष्ट्यपवादः, तत्र षष्ट्यपवादः अस्ति तत्र इति एतावत् एतस्य सूत्रस्य विवरणमस्ति। बालमनोरमापि पर्याप्तरूपेण तत्र अस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। अग्रिमं सूत्रं स्पृहेरीप्सितः इति सूत्रमस्ति। स्पृहेः ईप्सितः इति द्विपदं सूत्रम्।
स्पृहेरीप्सितः इति पदं सूत्रं स्पृह धातु, स्पृह धातोः प्रयोगः अत्र, तत्र स्पृहयति इति, तत्रापि स्पृह धातु, स्पृह धातोः निच् निच् भवति, तत्र स्पृहि इति अस्ति, यदा तत्र स्वार्थिक निच् अस्ति, स्वार्थिक स्वार्थे निच् भवति, स्वार्थे निच् भवति चेत् तत्र किं भवति, स्पृहि इति भवति, दर्शयामि। एकक्षणं, स्पृ इति अस्ति खलु, तत्र चुरादिगणे अस्ति, एकक्षणे दर्शयामि। एतस्य मुद्रणे किञ्चित् कष्टं, तत्र पश्यतु, तत्र एतदस्ति स्पृह ईप्सायाम् इति अस्ति। स्पृह ईप्सायाम् इत्यत्र चुरादिगणे अस्ति, चुरादिगणे अस्ति, उभयपदी अस्ति, स्पृहयति इत्यपि प्रयोगः अस्ति, स्पृहयते इत्यपि प्रयोगः अस्ति। तत्र एवमस्ति, स्पृहयति स्पृहयति इति अस्ति। तत्र एवं स्पृहयतेः प्रयोगे इत्युक्ते स्पृह धातोः प्रयोगे इत्यर्थः, स्पृहयतेः प्रयोगे इति अस्ति। स्पृह ईप्सायाम् इति चुरादौ अदन्तः, तत्र निच् अस्ति, स्पृहि इति भवति। किमर्थम् इत्युक्ते स्वार्थे, चुरादिगणे सर्वेभ्यः धातुभ्यः स्वार्थे निच् भवति इति स्पृहि। तर्हि स्पृहयति इति रूपम् इति भवति। स्पृहयति इत्यर्थे तद् स्पृहयति इति ईप्सति, ईप्सते इत्यर्थः, अर्थात् रोचते, तस्य इच्छा अस्ति इति, तत्र तस्मिन् विषये रुचिरस्ति इति अर्थः। तद् तर्हि तादृश स्पृहयतेः प्रयोगे इष्टः यस्मै तत्र स्पृहा अस्ति, यस्मै स्पृहा अस्ति अथवा यः इच्छति तस्मात् इति, तदेव ईप्सितः इति प्रयोगः। ईप्सितः इति प्रयोगः, तस्य कृते अहं किञ्चित् एकं स्लैड् दर्शयामि, एकक्षणम्। एतत् पश्यतु, यदा एतम् उदाहरणेन सह पश्यामि, दर्शयामि। तत्र पश्यतु, बालिका पुष्पेभ्यः स्पृहयति इति एकं वाक्यं। तत्र पश्यतु, स्पृहयतेः प्रयोगे इष्टः सम्प्रदानं स्यात्, इष्टः सम्प्रदानं स्यात् इति अस्ति। बालिका पुष्पेभ्यः स्पृहयति इति वाक्यं। बालिका पुष्पेभ्यः स्पृहयति इत्यस्मिन् वाक्ये तत्र किमस्ति, तत्र स्पृहा नाम ईप्सा इत्यर्थः। अत्र स्पृहयतेः प्रयोगः अस्ति, पुष्पाणि च इष्टानि, अतः पुष्पाणां सम्प्रदानसंज्ञा भवति, ततः चतुर्थी भवति, चतुर्थी सम्प्रदाने इति सूत्रेण। तत्र एवमस्ति। तत्र किञ्चित् विशिष्टं विवरणम् अस्ति। किमस्ति पश्यतु, केवलम् इष्टत्वे सम्प्रदानसंज्ञा भवति, इदं विज्ञेयं। किमस्ति तत्र नियमः, केवलम् इष्टत्वे, यदा ईप्सित इति एकः विषयः, ईप्सिततम इति अपरः विषयः। वयं जानीमः, ईप्सिततमस्य तु कर्मसंज्ञा भवति, ईप्सिततमस्य तु कर्मसंज्ञा भवति इति वयं जानीमः, कारणं तदितः पूर्वमपि अस्माभिः दृष्टमस्ति। तत्र इदं विज्ञेयं, किं, केवलम् इष्टत्वे सम्प्रदानसंज्ञा, तदा पुष्पेभ्यः स्पृहयति इति प्रयोगः भवति। यदि इष्टतमः भवति चेत् कथं भवति, इष्टतमत्वे तु सम्प्रदानसंज्ञा न भवति, इष्टतमत्वे तु सम्प्रदानसंज्ञा न भवति, तत्र का संज्ञा भवति, किन्तु कर्मसंज्ञैव भवति।
तत्र तु कर्मसंज्ञैव भवति इति नियमः। कर्मसंज्ञा भवति चेत् तत्र किमस्ति, इष्टतमत्वे तु सम्प्रदानसंज्ञा न भवति, किन्तु कर्मसंज्ञैव तदा पुष्पाणि स्पृहयति इत्यपि प्रयोगः भवति। पुष्पाणि स्पृहयति इत्यपि तत्र प्रयोगः सम्भवति इति तस्य आशयः। तदेव अत्र सिद्धान्तकौमुद्यां भवन्तः द्रष्टुं शक्नुवन्ति। पश्यतु, स्पृहयतेः प्रयोगे इष्टः सम्प्रदानं स्यात्, पुष्पेभ्यः स्पृहयति इति प्रयोगः। ईप्सितः किम् इति प्रश्नः तत्र पदप्रयोजनं तत्र दर्शयति। तत्र पश्यतु, एतदेव तत्र सिद्धान्तकौमुद्यामपि पश्यतु, स्पृह ईप्सायाम् इति चुरादौ अदन्तः, ततः स्वार्थे णिचि अल्लोपस्य स्थानिवत्वात् लघुपथगुणाभावे तत्र तत्र एवम् एकनियमः। तत्र स्पृह धातु अस्ति चेत् तत्र सामान्यतः पुगन्धलघुपथस्य इति सूत्रेण तत्र ऋकारस्य स्थाने गुणः भवितुम् अर्हति, परन्तु तत्र अल्लोपः स्वार्थे णिच् भवति। अल्लोपः तत्र अस्ति, तस्य स्थानिवद्भावात् लघुपथगुणाभावः तिङन्तविषयः। एनिवे तत्र स्पृह इत्येव भवति, स्पर्हयति इति रूपं तु न भवति। अन्यथा तत्र भवितुम् अर्हति। यदा यदा तत्र चुर धातु अस्ति, चुर धातु भवति चेत् कथं भवति, तत्र णिचि चोरयति इति भवति, तत्र गुणः भवति। चुर धातोः चोरयति इति प्रयोगः भवति। तर्हि स्पृह धातोः स्पर्हयति इति प्रयोगः करणीयः खलु इति एकः प्रश्नः अस्ति। तस्य उत्तरमेव तदस्ति, तत्र नास्ति। तत्र लघुपथगुणः तत्र न भवति, पुगन्धलघुपथस्य इति गुणः तत्र न भवति। स्पृहि शब्दात् षष्ठी एकवचनं, तत्र स्पृहयतेः इति प्रयोगे इति अध्याहार्यं, स्पृहतेः प्रयोगे इति। तत्र पुष्पेभ्यः स्पृहयति इत्येव स्यात्, न तु पुष्पाणि स्पृहयति इति एकः प्रश्नः। तर्हि एवं चेत् पुष्पेभ्यः स्पृहयति इत्येव रूपं भवति खलु, पुष्पाणि स्पृहयति इति भवति वा? अभवति, तत्रापि भवति, तादृशं रूपमपि भवति। उभयं तु इष्यते, उभयं तु इष्यते। पश्यतु, उभयं तु इष्यते। तत्राह किम्, ईप्सितमात्र इति। अत्र पश्यतु सूत्रे, ईप्सितमात्रे इयं संज्ञा। यदि केवलम् ईप्सा, केवलम् इच्छा, केवलम् ईप्सा अस्ति चेत् सम्प्रदानसंज्ञा। परन्तु ईप्सिततमम् उत्कट इच्छा अस्ति, उत्कट इच्छा भवति, ईप्सिततम इति भवति न, अत्यन्तम् इति यत्र भवति, तत्र प्रकर्षेण ईप्सितविवक्षा यत्र भवति, तत्र तु किं भवति, तत्र तु परत्वात् कर्मसंज्ञा। परत्वात् कर्मसंज्ञा किं सूत्रं, कर्मणि कर्तुः ईप्सिततमं कर्म, तत्र 1,435 अस्ति। ईप्सितमात्रे तु कर्ता, अन्यथा तु परसंज्ञा अस्ति। का संज्ञा, कर्तुरीप्सिततमं कर्म इति। तर्हि विप्रतिषेधे परं कार्यं, विप्रतिषेधे परं कार्यम् इति नियमानुसारं तत्र कर्मसंज्ञा एव भवति। तदेव उक्तम्, ईप्सिततमविवक्षायां, प्रकर्षविवक्षायां तु परत्वात्, परत्वात् इति स्पृहेरीप्सितः इति सूत्रात् परसूत्रमस्ति, कर्तुरीप्सिततमं कर्म इति सूत्रं। तस्मात् तत्र किं भवति, परत्वात् विप्रतिषेधे परं कार्यम् इति नियमात् तत्र किं भवति, कर्मसंज्ञा भवति इत्यर्थः, कर्मसंज्ञा भवति इत्यर्थः। तत्र पुष्पाणि स्पृहयति इति प्रयोगः भवति, पुष्पाणि स्पृहयति इति प्रयोगः भवति। तत्र एवं तत्र द्विधा रूपाणि भवन्ति। यदा तत्र ईप्सामात्रे तु पुष्प ईप्सामात्रे तु किं भवति, तत्र तत्र सम्प्रदानसंज्ञा, सम्प्रदानसंज्ञा भवति चेत् सम्प्रदाने चतुर्थी, तत्र किं भवति, तत्र चतुर्थी विभक्ति भवति, पुष्पेभ्यः स्पृहयति। प्रकर्षविवक्षा भवति चेत् ईप्सिततमः भवति, ईप्सिततमः भवति चेत् परत्वं भवति, विप्रतिषेधे परं कार्यमिति सूत्रेण तत्र कर्तुरीप्सितमं कर्म इति सूत्रेण, कर्म इति सूत्रेण तत्र कर्मसंज्ञा भवति। तर्हि ईप्सितमात्रे इति पुष्पाणि स्पृहयति इत्यपि भवति। तत्र यदा यदा ईप्सितमात्रस्यापि विवक्षा यदि न भवति, तत्र केवलं विषयता भवति, ईप्सितत्वमपि नास्ति, ईप्सिततमत्वमपि नास्ति, केवल विवक्षा भवति,
तर्हि तत्र सम्बन्धमात्रविवक्षायां तत्र षष्ठी अपि भवितुमर्हति। अर्थात् पुष्पाणां स्पृहयति इत्यपि प्रयोगः अस्ति। पुष्पाणां स्पृहयति इत्यपि तत्र प्रयोगः भवितुमर्हति। पुष्पाणां स्पृहयति इति तत्र एवमस्ति। अर्थात् अत्र विशेषावस्थायां सम्प्रदानसंज्ञाविधायकं सूत्रमस्ति एतत्। विशेषावस्थायां तत्र सम्प्रदानसंज्ञा विधीयते। एतत् सर्वं विशेषसम्प्रदानसंज्ञाविषयः चलति। विशेषावस्थायां सम्प्रदानसंज्ञा चलति अत्र। अर्थात् इतः पूर्वतनसूत्रमपि विशेषावस्थायामेव अस्ति। एतदेव विचार्य आचार्यः अत्र अत्रापि प्रयोगः दत्तः अस्ति। भवन्तः द्रष्टुं शक्नुवन्ति। तत्र पश्यतु यथा तु ईप्सितत्वस्यापि तत्र पुष्प एतदेव मया उक्तं। पश्यतु यदा तु ईप्सितत्वस्यापि न विवक्षा, किन्तु केवलं विषयतामात्रविवक्षा, केवलं सम्बन्धमात्रविवक्षा। तत्र तु पुष्पाणां स्पृहयति इति साधु इति अस्ति। पुष्पाणां स्पृहयति इति तत्र अस्ति। षष्ठी अपि भवति। तस्य एवमस्ति। कुमार्यैव कान्तस्य त्रस्यन्ति स्पृहयन्ति च। कुमार्यः कान्तस्यैव त्रस्यन्ति स्पृहयन्ति च इति कान्तस्य इति प्रयोगः तत्र दृष्टः। कान्तस्य इति प्रयोगां तत्र इति कृत्वा आचार्यः कथयति अत्र षष्ठी विभक्तिरपि भवितुम् अर्हति इति। तस्य प्रमाणम् एतदस्ति। तत्र वाक्यपदीयेपि एवमस्ति। अर्थात् स्पृहयति इत्यस्य प्रयोगे कर्मसंज्ञायाः शेषषष्ट्याश्च अयम् अपवातः इति स्थितम्। अर्थात् एतत् सिद्धान्तकौमुद्यां नास्ति। सिद्धान्तकौमुद्यां पुष्पाणि स्पृहयति इति अस्ति, पुष्पेभ्यः स्पृहयति इति अस्ति। पुष्पाणां स्पृहयति इति प्रयोगः नास्ति, सिद्धान्तकौमुद्यां नास्ति। बालमनोरमायां तत्र बालमनोरमाकारः वाक्यपदीयस्य मतं अत्र स्वीक्रियते। तर्हि पुष्पाणां स्पृहयति इति अपि प्रयोगः साधुः, तत्र संशयः नास्ति इति तत्र एवम् अस्ति। परन्तु एतत् सर्वं वादविवादं पुष्पाणि स्पृहयति पुष्पाणां त्याद्य इत्येव अन्यत्र विस्तरः अस्ति। हेलाराजमतमस्ति, एवं चर्चायाम् अस्ति। अस्तु, नाम एतावदेव तत्र तस्मिन् विषये बहु उक्तं मया। पर्याप्तम् इति मन्ये एतस्मिन् सूत्रविषये। एतेन सह वयम् अद्य अत्र तिष्ठामः। भवद्भ्यः सर्वेभ्यः गुरुपूर्णिमायाः शुभकामनाः। शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। नमो नमः आचार्य।